वत्स, अद्य त्वं कियत् क्रीडितवान्? क्लान्तोऽसि वा? अम्बा, अहं मित्रैः सह क्रीडितवान्। क्लान्तः नास्मि, परन्तु किञ्चित् विश्रामम् इच्छामि। साधु, क्रीडायाः परं विश्रान्तिः आवश्यकेव। वद, यदि क्रीडायाम् अपजयं प्राप्स्यसि तर्हि किं करिष्यसि? अहं मम मित्रैः सह पुनः अभ्यासं करिष्यामि। एवमेव, एकस्य बलं सीमितं भवति, किन्तु सहकारेण महान् बलः उत्पद्यते। अहम् अवगतम्, अम्बा। कृपया कथां वदतु। मम हृदयम् उत्सुकम् अस्ति। शृणु तर्हि, अद्य अहं तुभ्यं हितोपदेशात् एकां शिक्षाप्रदां कथां वक्ष्यामि। तस्य नाम अस्ति अल्पानामपि वस्तूनां संहतिः कार्यसाधिका।